श्रीवेङ्कटाद्रिनेयः कमलाकामुकपुमान् अभङ्गुरविभूतिर्नस्तार्गयितुमङ्गलम् कन्दर्पकोटिसदृशं कमनीयवेषं मुक्तावलीललितकण्ठमुदारहारं पीताम्बरद्युतिविराजितदिव्यदेहं श्रीवेङ्कटेशोपरात्मनि सन्निधत्तां ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवोपास्महे। नमः सभाभ्यः सभापतिभ्यश्च अभिमञ्चं विराजमानेभ्यः सर्वेभ्यः अपि मदीयान् नमस्कारान् आदौ प्रदाय अत्र विद्यमानाः ये तावत् मुख्यभूताः भवन्ति अस्याः परिषदः तत्र रक्षणे अस्माकमपि मार्गदर्शकाः भवन्ति आचार्याः वेङ्कटकुटुम्बशास्त्रिवर्याः। ते वस्तुतः अस्माकं भूचरणानां कीर्तिशेषाणां पद्मविभूषण बिरुदभाजान् आचार्य एन्.एस्. रामानुजताताचार्यवर्याणां प्रियशिष्याः अपि भवन्ति ते। अहम् अधुनापि स्मरामि तेषां सविधे एते तावत् चित्सुखीग्रन्थं तत्र पठन्तः आसन्। तादृशाः महानुभावाः सम्प्राप्ताः सन्ति। एवमेव अत्र विशेषज्ञाः भवन्ति आचार्याः श्रीपादं सुब्रह्मण्यं महोदयाः बहुषु शास्त्रेषु निष्णाताः भवन्ति। एवं मम अग्रजकल्पाः भवन्ति आचार्याः वरप्रसादमूर्तिमहोदयाः। अस्माकमेव विद्यापीठे एते तावत् साहित्य आचार्याम् एवं विद्यावारिधिं च कृतवन्तः। एते सर्वेपि सन्ति। एवं ये तावत् अस्याः निदेशकाः भवन्ति परिषदः नीलकण्ठन् महोदयाः। ते अत्यन्तं छात्रवत्सलाः भवन्ति। कीलकभाषणार्थं माम् आहूतवन्तः। एकं वाक्यम् उक्तवन्तः। तस्मिन् वाक्ये मम सहमतिः नास्ति। रङ्गनाथन् महोदयाः विजयसारथिवर्याणां सर्वान् ग्रन्थान् पठितवन्तः इति। तत्र अहं सम्पूर्णं न पठितवान् एव। अतः आदौ तदेव वदामि। नाम तेषां ग्रन्थाः ये भवन्ति ते अत्यन्तम् आकर्षकाः भवन्ति। अतः तदा तदा अस्माभिः दृष्टमस्ति। वस्तुतः कीलकभाषणार्थम् अहम् अनर्हः इत्येव अहं चिन्तयामि। यतोहि किं भवति, महान्तः सन्ति अत्र विद्यापीठीयाः बहवः सन्ति। आचार्याः पुरुषोत्तमशर्माणः अपि सन्ति। किन्तु प्रेम्णा आचार्य विजयसारथिवर्याणाम् अयमपि जनः भाषणमिति एकं पदं दत्तमस्ति। तत्र सुब्रह्मण्यमहोदयेन तावत् अंकुरवागीशः इति उक्तवान् अस्ति। यदा अस्माभिः एकं दृश्यचित्रं दृष्टम्, एतेषां या तावत् तत्र साहिती भवति। वस्तुतस्तु एकः श्लोकः साहित्य प्रपञ्चे सर्वदापि प्रकाशमानो भवति। अपारे काव्यसंसारे कविरेव प्रजापतिः अथवा कविरेकः प्रजापतिः। यथास्मै रोचते विश्वं तथेदं परिवर्तते। तस्य श्लोकस्य तत्र एते एव उदाहरणभूताः भवन्ति आचार्याः श्रीभाष्यं विजयसारथिवर्याः एव। दिनत्रयं तावत् अत्र एतेषां साहित्यविषये अस्माकमेव बहवः विद्वांसः पत्रसमर्पणं कुर्वन्ति। एकैकं पुस्तकम् एकैकं विषयम् आधृत्य ते सर्वेपि वदन्ति। एवञ्च एकः श्लोकः सर्वदापि सर्वस्यापि एतादृशः श्लोकः नास्ति। युगकर्ता युगोद्धर्ता चक्रवर्ती युगस्य च सरस्वती सुतोत्तंसः जीयात् विजयसारथिः। यदा एतेषां नाम अस्माभिः श्रुतं श्रीभाष्यं विजयसारथिः, तदानीं श्रीभाष्यम् इत्ययं ग्रन्थः अस्माकं ताद्वैत सिद्धान्ते
भगवद्रामानुजाचार्यैः विरचितः अयं ग्रन्थः वेदव्याससूत्राणां भाष्यमस्ति। इदं श्रीभाष्यत्वेन कदा प्रथितमस्ति इति चेत् इदं व्याख्यानम् अत्र सरस्वती सुतोत्तंसः इति एकं पदमस्ति, एकं वाक्यमस्ति। काश्मीरदेशे सरस्वत्याः अनुग्रहः यदा एतैः भगवद्रामानुजाचार्यैः प्राप्तः अस्ति तदानीं श्रीभाष्यमिति नाम तावत् आगतमिति अस्माकं तत्र अस्ति इतिहासः। अतः एते तावत् सरस्वती सुतोत्तंसः इत्यत्र नास्ति संशीतिः। एवमेव अनन्तरम् एकः विषयः अस्ति, यदा यदा एतान् पश्यामि, यदा यदा एतेषां तावत् ग्रन्थान् वयं पश्यामः तदानीम् इदं तु भाग्यनगरमस्ति। भाग्यनगरे विद्यमानाः सर्वेपि सौभाग्यशालिनः एव। वयमपि सौभाग्यशालिनः अधुना सञ्जाताः अत्र आगताः इति कृत्वा। प्रतापरुद्रीये एकः श्लोकः विद्यते। तं श्लोकं तावत् अहं मुदा जिहीर्षामि। तत्र यदा प्रतापरुद्रदेवस्य गुणान् वदति विद्यानाथः, महाकुलीनतौज्ज्वल्यं महाभाग्यमुदारता तेजस्विता विदग्धत्वं धार्मिकत्वादयो गुणाः इति तत्र विदग्धत्वम् अथवा पाण्डित्यमित्यत्र एकः श्लोकः अस्ति। एतं श्लोकं एतेषु महाकविषु महापण्डितेषु अहम् अन्वेतुमिच्छामि। गोष्ठीभिः परितोषयन् बुधगणान् षड्दर्शनी सीमभिः सत्सारस्वतमार्गदर्शनचणैः आतोद्ययोग्यक्रमैः ध्रुवन् संसदि वैदिकान् विहरते श्रीकाकतीन्द्रो नृपः इति श्लोकः। अहं किं वदामि, ध्रुवन् संसदि वै अन्ये सर्वेपि एवमेव ध्रुवन् संसदि वैदिकान् विजयते श्रीसारथिर्धीधनः श्रीसारथिर्धीधनः इति अत्र अस्माभिः वक्तुं शक्यते इति मम अभिप्रायः। एवं विश्वगुणादर्शचम्पू मध्ये वेदान्तदेशिकानां विषये कश्चन श्लोकः प्रस्तुतः। तत्र वेङ्कटाद्वैः इति महाकविः। तत्र अयं श्लोकः एतेषुपि अस्माभिः तत्र विशेषरूपेण वक्तुं शक्यते। नानाम्नाय परिश्रमं कलयतां नास्त्येव शास्त्रेषु धीः। नानाम्नाय परिश्रमं कलयतां नास्त्येव शास्त्रेषु धीः। सत्योरप्युभयोस्तयोर्न सुलभा साहिक्षितौ साहिति। अप्येतासु सतीषु नास्ति विनयो नाचार भक्ति क्षमा। चातुर्यः स च सा च सा च स च तामश्चालम्ब्य खेलन्त्यमुम् इति एकः श्लोकः। नाम ये ये विषयाः केचन सम्यक् वेदान्तेषु कृतभूरिपरिश्रमाः भवन्ति, अन्येषु तावत् तेषां कदाचित् पाण्डित्यं न भवेत्। किन्तु एतेषां विषये अप्येतासु सतीषु नास्ति। नाम एकस्य तावत् वेदे ज्ञानमस्ति, वेदान्ते ज्ञानमस्ति, कदाचित् साहित्ये ज्ञानं न स्यात्, अन्येषु शास्त्रेषु ज्ञानं न स्यात्। किन्तु सर्वेषु अपि विषयेषु यस्य तावत् तत्र पाण्डित्यं वा ज्ञानमस्ति सर्वं भवतु नाम। सर्वेषु विषयेषु एतेषां तादृशं पाण्डित्यं भवतु नाम, किन्तु विनयः न भवति, आचारः न भवति, भक्तिः न भवति, क्षमापि न भवति। किन्तु एते सर्वेपि विषयाः एतान् आलम्ब्य खेलन्ति इत्येव रूपेण तत्र देशिकचरणानां विषये या उक्तिः वेङ्कटाध्वरिणा तावत् तत्र उक्ता अस्ति, या उक्तिः तावत् तत्र स्तुता अस्ति, या उक्त्या स्तुतिः कृता सा एतेषां विषयेपि अन्वेति इति मम अभिप्रायः अस्ति। वस्तुतस्तु किं वा वक्तव्यम्। इदानीम् अमृतं लभ्यते चेत् अस्माकम् आवेशः अधिकः भवति।
सर्वमपि पातव्यं सर्वमपि स्वीकर्तव्यमित्येव मम एकमपि न त्यक्तव्यं यदा पश्यामि तदानीं शून्यं जातं किं वा स्वीकरोमि कीदृशं काव्यं स्वीकृत्य अथवा कीदृशं ग्रन्थं स्वीकृत्य अहं तावत् वक्तुं प्रभवामि इति मम तावत् तत्र कश्चन संशयः एव आगतः अथापि एवं रूपेण वक्तुमिच्छामि एते किमर्थम् एतादृशरूपेण युगकर्ता युगोद्धर्ता इति तर्कवागीशभट्टाचार्याणां इयम् उक्तिः अस्ति यतोहि एतेषां वैदुष्यं दृष्ट्वा तेषां तावत् स्तवनं जातमित्येव वयं तावत् विशेषरूपेण वदामः अत्र एतेषां विषये अस्माभिः बहु तावत् वक्तव्यमस्ति किन्तु समयाभावः अपि अस्ति किमर्थं नाम केवलं तत्र स्पर्शः करणीयः अन्यत् किमपि नास्ति यतोहि भवन्तः आगत्य एते ग्रन्थाः सन्ति अस्मिन् विषये अन्येपि तत्र भाषणं कुर्वन्ति अतः इति केवलं टच् कृत्वा तत्र अस्माभिः त्यक्तव्यमस्ति इदानीं प्रतिभावन्तः ये कवयः भवन्ति ते तावत् कदाचित् पद्यकाव्ये एवं गद्यकाव्ये अथवा चम्पूकाव्ये निष्णाताः भवन्ति किन्तु सर्वासु अपि प्रक्रियासु एतेषां महती गतिः विद्यते तां गतिम् अहं वक्तुम् असमर्थः यतोहि षोडशकलानिधिः षोडशोपचारः अतः तद्वत् एतेषां तावत् षोडशसु प्रक्रियासु महती गतिरस्ति सर्वेपि सम्यक् आस्वादनं कुर्वन्त्येव संस्कृतभाषायाम् एतेषां या गतिः विद्यते गद्यरचना सर्वोपि सर्वं कर्तुं न शक्नोति ये तावत् पद्यकाव्यरचयितारः भवन्ति गद्यकाव्ये कदाचित् असमर्थाः भवेत् गद्यकाव्यरचनायां ये निष्णाताः भवन्ति ते पद्यकाव्ये तावत् निष्णाताः न भवेयुः अत्र न हि निन्दान्यायः उच्यते गद्यरचना या भवति गद्यं कवीनां निकषं वदन्ति अहम् अन्यदपि वक्तुं शक्नोमि कुत्रापि अतिशयोक्तिर्नास्ति बाणोच्चिष्टं जगत्सर्वमिति उक्तिः विद्यते श्रीभाष्योच्चिष्टं जगत्सर्वमिति वक्तुं शक्यते यतोहि तादृशरूपेण वयं यत् न जानीमः सूक्तसाहित्यमपि अस्माभिः दृष्टम् उषःसूक्तं रूपसूक्तमिति एकाङ्गी आर्यभारती एवं तावत् प्रहसनं गेयसाहित्यं महाकाव्यं प्रतापोदीप्त्या उदाहरणकार्यम् अनुवादम् एवं व्याख्यानं तदुक्तं किल प्रहेलिकाविषये तावत् अस्माभिः दृष्टं किल तत्र तादृशरूपेण इदानीमेव उक्तवान् अस्माकं सुब्रह्मण्य गीताञ्जलि रवीन्द्रनाथस्य अनुवादः अस्ति ग्रन्थः लभ्यते समीचीनम् एवं स्तोत्रसाहित्यमस्ति विविधशतकानां स्तुतीनां सुप्रभातादीनाम् एवं नाटकम् एवं तत्र तेलुगुभाषायां मालिकावृत्तम् इत्यादि पाञ्चालायिष्टकम् इत्येवरूपेण अस्ति कश्चित् एतैः उक्तं करपत्रस्वामिनः एकः श्लोकः तैः उक्तः अस्ति स च श्लोकः स्मार्यते भवन्तं वृणुते विद्या एतां दृष्ट्वा भवन्तं वृणुते विद्या सारथे नैकशस्वयं महालक्ष्मीः पराशक्तिः प्रसूरिव सदावती इत्येवं रूपेण आशीर्वादः प्रदत्तः अस्ति एवं वृद्धाः शिष्याः गुरुर्युवा इत्येवं रूपेण एतेषां बाल्यकाले एतेषां तत्र प्रतिभा विशेषं दृष्ट्वा गुरवः अपि आश्चर्यचकिताः इति अस्माभिः तत्र पुस्तकेषु पठितम् अस्माभिः न दृष्टं किन्तु पुस्तकरूपेण वयं तावत् प्राप्तुं शक्नुमः तत्र मन्दाकी किं वा वक्तव्यं तादृशं काव्यं तत्र कथमस्ति मन्दाकिनी यथा चम्पूरामायणे गङ्गायाः विषये एकं श्लोकं वदति भोजराजः आजानपावनक्षीरां वृषानन्दविधायिनीं श्रुतिप्रणयिनीं सोऽयम् आपगामिव इति आजानपावनक्षीरां वृषानन्दविधायिनीं
विधायिनीं श्रुतिप्रणयिनीं सोऽयम् आपगामिव इति अत्यद्भुतः श्लोकः। नाम भगीरथप्रयत्नः सर्वैः ज्ञायते। तत्रैव भोजराजः वदति अमर्त्यसरितं कर्तुं मेने मर्त्यतरङ्गिणी। अमर्त्यसरितं मर्त्यतरङ्गिणी अतीव वस्तुतः काव्यं यद्भवति काव्यात् यः आनन्दः प्राप्यते स च आनन्दः अन्यस्मात् न प्राप्यापि कश्चन बाधः अस्ति। अत एव अप्पय्यदीक्षितेन्द्राः तत्र वदन्ति काव्यार्थचोराः द्विगुणी भवन्ति। गृह्णन्तु सर्वे यवकृतः गृह्णन्तु सर्वे यनिवायते च। अरे स्वीकुर्वन्तु रा। अनन्तरं न स्मर्यते अद्यापि रत्नाकर एव सिन्धुः। अधुनापि रत्नाकर एव सिन्धुः इत्येव। तद्वत् एतेषां वयं कालिदासादि प्रभृतीन् कालिदासः एवम् अन्ये कवयः तद्गुणकथनं हितम् अतहितमेषां सदैव सहवासः इति भावनया एव अहम् आगतः। नान्यत् तैः उक्तं केषाञ्चन कश्चन क्लेशः स्यादेव तैः अपि एवम् उक्तमस्ति। किन्तु कुत्रापि भवन्तु नाम दृष्ट्वा प्रणिपत्येव गच्छामः। तत्र तावत् सन्देहः नास्त्येव। अतः तादृशरूपेण एतेषां तावत् गङ्गा प्रवाह इव सा मन्दाकिनी। तत्रत्यान् विषयान् वयम् अहं किं वा वदामि। केचन तावत् सम्यक् तत्र विलिख्य आगतवन्तः स्युः। सेन्त्यते यस्य लीलया तं वन्दे पेरुभट्टाख्यं लक्ष्मीकान्तं महागुरुमित्येवं रूपेण वदति। अत्यन्तं तत् इदं तु वीरभारतं नकारात्मकैक्येवं रूपेण एते तावत् तत्र उक्तवन्तः अस्ति। एवं तत्र धातुप्रयोगाः अस्मिन् काले अस्माकमपि बहुत्र भ्रमः जायते। परस्मैपदी वा आत्मनेपदी वा उभयपदी वा एतेषां तथा एतादृशरूपेण अस्य सर्वस्य विवरणम् अहं न करोमि। समयः अपि तत्र 25 मिनिट्स् दत्तमस्ति। अतः अन्येषां कृते दातव्यमस्ति इति। एवम् अनन्तरम् अन्यत्र किमस्ति एतत् सर्वं कदा वयं पठितुं शक्नुमः। एकैकस्यापि तत्र धातु प्रयोगः यः भवति तस्य सर्वस्यापि अर्थं कदा ज्ञातुं शक्नुमः। एतैः उक्तं मया सर्वं पठितमिति मया किमपि न पठितमिति अधुना भवन्तः साक्षात् कुर्वन्तु। अतः कल्लते मल्लते गुणरियन् मण्डले कञ्चते काञ्चते घनतमो मण्डल मल्ल कञ्च काञ्च शल्ब गल्ब त्रकी वगी इत्यादि धातुरूपप्रयोगाः तावत् कृताः सन्ति। वेगेन दोद्रोति मन्दाकिनी वादेन सोऽस्रोति मन्दाकिनी इत्येवं रूपेण तत्र अस्ति। एवं नामधातुप्रयोगाः अपि तत्र बहवः तत्र विशेषरूपेण कृताः सन्ति। अनन्तरं किमस्ति वस्तुतः ये तावत् पण्डिताः भवन्ति अन्यथा न चिन्तनीयं। कदाचित् ते तत्र संस्कृतभाषायाः विषये जननी जन्मभूमिश्च स्वर्गादपि गरीयसे इत्युच्यते। देशभक्ति परायणाः कदाचित् न भवेयुः। अतः एते तावत् मातृदेशं प्रीणयानुज शङ्खारावः एते सर्वेपि देशभक्तिपरकाः तत्र ग्रन्थविशेषाः भवन्ति। तत्र शङ्खारावः इति एकं श्लोकं यदा अहं दृष्टवान् तदानीम् आಳ್वार्सुरेः सन्ति किल 12 आಳ್वार्सुरेः तेषां स्मरणं मया कृतं। किं नाम त्रयः वैद्याळ्वार् भूदत्ताळ्वार् पेयाळ्वार् त्रयः भूतं सरश्च महदाह्वयः इति तेषां। ते सर्वेपि एकत्र अन्धकारे आसन्। तदानीं भगवान् स्वयं भागवतानां स्पर्शं प्राप्तुम् ऐच्छत्। तदानीं तस्मिन् काले अन्धकारः ज्योतिः कापि नास्ति। एकैकः अपि एकैकं दीपज्योतिं तावत् स्वीकृतं। तत्र
तद्वत् अत्र एते किं वदन्ति स्वराज्य भाजन दीपं ज्योति स्वतन्त्रताख्यं स्वशक्तिवर्ति ज्वलन्निज असृक्तैलेन प्रतिकलं सभाजै निरन्तरायम् स्वराज्य भाजनम् इति नाम स्वराज्यमिति भाजनं नाम पात्र स्वराज्यमिति पात्रं तत्र स्वतन्त्रता इत्याख्या दीपज्योतिः वर्ति तावत् गतिः तेलङ्गाणा प्रान्ते तत्र संस्कृतभाषायाः गतिः कथं शोचनीया अस्ति तस्मिन् समये उद्धरणं कृतवन्तः आचार्य वेङ्कटकुटुम्बशास्त्रिवर्याः इति उक्तम् अत एव वयं सर्वे 20 वर्षानन्तरमपि अत्र स्थित्वा वयं तावत् संस्कृतभाषां शृणुमः 20 वर्षेभ्यः किम् आचार्याः अहम् अत्र आगमिष्यामि चिन्तितवन्तो वा नास्ति किल ते स्वयं तत्र प्रत्यक्षीभूतास्त भारती बलिपुरं याति प्रभो पालय कथं तेषां वेदना संस्कृतभाषायाः ईदृशी स्थितिर्वा इति तेषां भावना कथम् अतः एतादृशरूपेण एतेषां तावत् विषयाः विद्यन्ते अन्यदपि एतैः उक्तं रासके विषये मया सह विषयः स्वीकृतः किन्तु कीलकभाषणं तैः कृतम् इति कृत्वा मया तत्र अस्ति वस्तुतः यः गृहस्थः भवति तस्य तावत् कीदृशः अनुभवः भवितव्यः कामायनम् इति तत्र भाजं नाभं नाभं जापं जापं सृष्यसि किम्बे पुष्टो भव सन्तुष्टो भव सन्तृप्तो भव सुखभोगैर्विविधैः एतदपि आवश्यकं किल ऋतुस्नाता विमां स्मरन् इत्यादिरूपेण अस्ति तद्वत् अत्रापि तत्र रामायणे एते गायकाः भवन्ति नीलकण्ठं भवति मम कण्ठः तथा नास्ति अतः ते बहु सम्यक् तत्र गानं कृतवन्तः तत्रापि किमस्ति वस्तुतः नाम अत्यन्तं समीचीनया रीत्या भजगोविन्दमस्ति तद्वत् रति साक्षाद्भूतं सुलभं सुकरं हित्वा तथ्यं कामानन्दं मिथ्याभूतं ब्रह्मानन्दं ध्यायं व्यर्थं शोचस् एतत् सर्वमपि किं भवति एतासु अर्थात् एते सर्वेपि कथं स्वीकार्याः नीलकण्ठविजयचम्पू मध्ये नीलकण्ठदीक्षितः स्वर्गस्य महिमानं वर्णयति स्वर्गस्य महिमानं वर्णयन् सर्वेपि कवयः सर्वेपि दार्शनिकाः सर्वेपि वेदान्तविदः असूयया स्वर्गं विन्दन्ति मोक्षं गच्छन्ति किन्तु ते वदन्ति लभ्यन्ते श्रुतिपाठशुष्कवदनाः मुक्ताः पदे वेधसः नव श्रुतिपाठशुष्कवदनाः वेदसः पदे लभ्यन्ते वैकुण्ठे तुलसीवनानि सुलभां तस्य सारं तथा एते तावत् लिखितवान् तत्र स्थापितवन्तः एवं यथा कृष्णो रक्षतु नो जगत्त्रयं गुरुः सर्वाः विभक्तयः भवन्ति तद्वत् रामानुजाचार्याणां विषये एते तादृशरूपेण लिखितवन्तः प्रथमा विभक्ति इत्यादि लिखितवन्तः तत्र एकं एतेषां गुरवः भवन्ति नल्लान् चक्रवर्ति रघुनाथाचार्यः तेष एते अपररामानुजाचार्याः इति भगवद्रामानुजाचार्याणां विषये याः सूक्तयः भवन्ति ताः सर्वाः अपि सूक्तयः एतेषु विषयः न भवेत् किन्तु एतेषां श्रीभाष्यं विजयसारथिवर्याणां तावत् सर्वेषु कदाचित् 64 कलाः याः भवन्ति तासु कलासु अपि एते तावत् निपुणाः इत्येव वयं तावतामां च समर्प्य पुनः विजयसारथिवर्याणां ये साहित्यग्रन्थाः भवन्ति तेषां विषये अस्माकमपि कदाचित् वयमपि डिलिट् विषये वा PhD विषये वा वयमपि तेषां ग्रन्थान् स्वीकर्तुं शक्नुमः इति एतावदुक्त्वा
सर्वेभ्यः अपि पुनरेकवारं कार्तज्ञं तावत् व्याहृत्य अहं विरमामि। नमस्कारः।